ಅಖಂಡ ಮಂಡಲಾ ಕಾರಂ ವ್ಯಾಪ್ತಮ್ ಎನ ಚರಾಚರಂ ತಪ್ಪದಂ श्रीगुरवे नमः तस्मै श्री गुरवे नमः परमहंसः पञ्चवटीं प्रति मास्टरादिद्वित्रभक्तैः सह गच्छन्नस्ति समयः मध्याह्ने द्विवादनम् अस्मिन् समये गङ्गायां ओघः आगच्छति अतः सः ओघं प्रतीक्षमाणः अस्ति श्रीरामकृष्णः भक्तान् ओघाः कियन्तः आश्चर्यकराः किंतु एक पश्य समुद्र समीपस्थ नद्याम ओघा किंतु समुद्रात दूरस्था नदी एकां दिशं प्रति प्रवहति अनेन कहा अर्थः सूच्यते अनेन अस्मा एक पाठ शिक्षि शक्यते भगवता अतीवस समीपस्थ भक्तिभादय जायन्ते कतिपयेषु उदाहरणार्थं ईश्वरकोटिषु महाभावः प्रेम अपि जायन्ते मास्टरम् ओघानां कारणं किं ते कथम् उत्पद्यन्ते मास्टरः पाश्चात्यखगोलशास्त्रं वदति ओघाः सूर्यचन्द्रयोः आकर्षणात् उत्पद्यन्ते इति एतस्य विवरणं दातुं मास्तरः भूमौ रेखाचित्रं लिखित्वा परमहंसाय सूर्यचन्द्रभूमीनां गतिं दर्शयन्नस्ति परमहंसः तान् प्रति एकनिमेषं दृष्ट्वा पर्याप्तं मम शिरोवेदना भवति इति अवदत् एतावति महातरङ्गस्य शब्दः आश्रुतः परमहंसः तत् स्थिरदृष्ट्या पश्यन्नस्ति दूरस्थाम् एकां नौकां दृष्ट्वा बालकवत् आक्रोशन्नस्ति तत्र पश्य तत्र पश्य तस्याः नौकायाः दुःस्थितिं तस्य गतिः का भवेत् इति परमहंसमास्टरौ पञ्चवट्याम् उपविष्टौ स्तः नारायणनामकशालाबालके परमहंसस्य महती प्रीतिः इदानीं तस्य विषये సహాదస్ శ్రీరామకృష్ణ నారాయణస్వసి ఖలు సవృద్ధై సర్వ సహ సమ్మిళతి విశిష్టాక్తి నాస్తిత్తు శక్యే अपि च सर्वे तस्मिन् स्निह्यन्ति वस्तुतः सः सरलः वा मास्टरः आम् सः अतीव सरलः इति भासते श्रीरामकृष्णः तव गृहं सः आगच्छन् भवति इति मास्टरः आम् द्वित्रिवारम् आगतवान् आसीत् श्रीरामकृष्णः एकं रूप्यकं त्वं तस्मै दातुं शक्नोषि वा उत अहं खालीं वदानिवा। वा मास्थरः मास्तु अहमेव ददामि श्रीरामकृष्णः अत्युत्तमं भगवति यस्य अनुरागः अस्ति तस्मै साहाय्यकरणं वरं तदा धनस्य सद्विनियोगः भवति